महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम ध्यायामि ध्यानं समर्पयामि आवाहयामि आवादेवताभ्यो नमः प्रणामः स्वागतः प्रतिमा स्थापना अभिमुखीकरण मुद्रा प्रदर्शया हृदयाय शिरसे स्वाहा शिखाषड कवचय नेत्राभ्यां षड अस्त्राय फट। ओम गं गणपतये नमः। हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि। भोगिष्ठामयो भवस्थान ऊर्जे दधातन महेरणाय यक्षसे योपश्यपदमानसस्य भाजनः सदैर्वमादरः रस्मारङ्गमाम वै शिक्षणदापोजनीयधातनः स्नानान्तरधातनं समर्पयामि। नमः सप्तकाञ्चनभूषणाय नमः हरिभक्ताय नमः हरिप्रियाय नमः सर्वशास्त्रार्थज्ञाय नमः सर्वाभीष्टप्रदाय नमः सपरिवार श्रीमहागणाधिपतये नमः। नानाप्रबलपत्र पुष्पाञ्जलिं समर्पयामि। पात्रं जनयन्तु देवाः साक्षात् प्रत्यक्ष दीपं संदर्शयामि। गणपतिगं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिश्चेदसादनम् मङ्गलाशासनमुरैर्मुदाचार्यपुरोगमै सर्वैश्चूर्वैराचार्ये सकृदायास्तु मङ्गलम्। गोविंदा गोविंदा जय बोलो गजानन महाराज की गणपति बप्पा मूर्ति ध्यानावाहन षोडशोपचारवाह देवताभ्यो नमः। सुप्रीताः सुप्रसन्नाः वरदा भवन्तु। ओं गं गणपतये नमः। यथास्थानं प्रतिष्ठापयामि। ओं यज्ञेन यज्ञमयजं तदेवाः तानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानस्तजं दे यत्र पूर्वे साध्याः सन्ति देवाः शोभनान अभिमुखीकरणमुद्राः प्रदर्श्य हृदयाय सरसे स्वाहा शिखाय षडकवचाय नेत्राभ्यां षड अस्त्राय फट वनमालमुद्राः प्रदर्श्य कलशोज्वरचक्रमुद्रां प्रदर्शयेत्। हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे आचमनीयं समर्पयामि औपचारिकेन स्नानं समर्पयामि। आपोगिष्ठापयो भवस्थान ऊर्जे दधातन महेरणाय चक्षसे योवश्यवतमोरसस्तस्य भाजयतेनः क्षतिर्वमातरः तस्मारङ्गवामव यस्य क्षया जिन्मता आपोजनीयधातनः स्नानान्तरं शुद्धाग्निं समर्पयामि। दीपं संदर्शयामि दुग्धहितं धीरजातवेन्द्रकामस्त्वं पुरुषं जगता आवे भ्रदग्न आगैः स्त्रियामा हरिपातया। गोविंद गोविंद सुदर्शन भगवान की अनया ध्यानावास ऐशान्यं हृदयेषु अनुष्ठनमस्त आज्ञेयं दत्प्रथमस्त सर्वासंपदस्त सर्वाशोभनमस्त अधार्यदेन कर्कोदकेन संयोध्य ओं शतधारकं सहस्रधारमपरिमितधारमच्छिद्रमनन्तमक्षयं परमं पवित्रं भगवान् वासुदेवः पूनात्। स्थानानि देशानि सहस्रबाहुवरेण्यनामा विरजासि नाम तेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षयन्तं तदमस्य जर्विप्रस्तुतिः कविः सुचेराजदा आबुधः उदग्नेस्तव शुक्रा भ्राजं तैरते तव ज्योति युश्चर्चयः। यदन्नेनातिरोहति एतावानस्य महिमा अदध्यायाकुश्च पूरुषः पादास्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धमुदैः पुरुषः पादास्येह भवात् पुनः तदा विश्वं व्यक्रामत साधनानशने अभि तस्मात् विराजजायत विराज अधिपुरुषः स जाताद्यरिच्छत पश्चाद्भूमिमथा पुरः यत्पुरुषेण हविषा देवा यज्ञवतन्वत वसन्त अस्यासीताद्यं ग्रीष्मयुद्धः सरद्धभिः
वाद्यं पशोकस्ताकश्चक्रे वायव्यान आरण्यां ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः रुजः सामानि जग्निरे छन्दाकंसि जग्निरे तस्मात् यजस्तस्मादजायत तस्मादस्माजायन्त एके च भयातदाः गावः जग्निरे तस्माज्जाता अजावयः यत्पुरुषं यदतोः कतिधाव्यकल्पयन् उभं किमस्य गौ बाहुः कामे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् सह नाववत् सह नौ भुनक्त सह वीर्यं करवावहै तेजस्विनावधीतमस्तमाविद्विषावहै ॐ शान्तिः आपोगिष्टामयो भवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वश्यवतमोरथस्तस्य भाजयतेनः क्षतिरिव मातरः तस्मारङ्गवामव यस्य क्षया जिन्वता आपो जनयधा जनः गोविंदा लक्ष्मी नारायण भगवान के राधा कृष्ण गणेश भगवान की लक्ष्मी देवी की ट्रिवेल मुरुगनक ट्रिवेल मुरुगनक ट्रिवेल मुरुगनक ध्रुवं दे राजा वरुणं ध्रुवं देव keep it flat ध्रुवं दे राजा वरुणं ध्रुवं देव बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं देव बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं do little bit abhishekam few drops आप्यायस्व समेदुदे विश्वदस्वमवृष्टियं भवावाजस्य संगते keep it this side ओम शांति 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 పాలతో కొంచెం అభిషేకం చేసేసి పుష్పాలు వేసేసి ఓం ఆప్యాయస్వ సమేదుదే విశ్వదస్వమవృష్ణియం భవావాదస్య ध्रुवं दे राजा वरुणं ध्रुवं देव बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं देवीजुषतां कांसोऽस्मितां हिरण्यप्राकार माद्राञ्ज्वलं दें दृप्तां तर्पयं दें पद्मे स्थितां पद्मवर्णां तामिहो बह्पये श्रियं चन्द्रां प्रभासां यशसा ज्वलं दे श्रियं लोके द्वारां दुरादर्शां नित्यपुष्टाङ्गरीशिनी ईश्वरी उपमन्नस्य मयि श्रीयतां यशः on the shade put some flowers சரி பரவாயில்லை శాంపిల్ ఇంటికి పంపించమంటారు లేకపోతే ఫోటో కంటే శాంపిల్ ఇంటికి పంపిస్తాను షూర్
सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विं शान्ति शान्ति शान्तिः మీరు ఫ్రంట్లో வச்சுருங்க பால் सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अभिभ्रतज्ञागः श्रियाम परिपातय त्रिवेल मुरुगनुक्कु त्रिवेल मुरुगनुक्कु त्रिवेल मुरुगनुक्कु ध्रुवं दे राजा वरुणां ध्रुवं देव बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् त्रिवेल मुरुगनुक्कु त्रिवेल मुरुगनुक्कु त्रिवेल मुरुगनुक्कु पुरुषं जगत् अभिभ्रतज्ञागः श्रियाम परिपातय ओम नमः पार्वतीपतये हर हर महादेव राजा वरुणां ध्रुवं देव बृहस्पतिः ध्रुवं त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् ओम नमः पार्वतीपतये हर हर महादेव शम्भो शङ्कर गामस्वं पुरुषं जगत् अभिभ्रतज्ञागः श्रियाम परिपातय ध्रुवं दे राजा वरुणां ध्रुवं देव बृहस्पतिः ध्रुवं द इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् अयं मुहूर्तः शुभमुहूर्तः अस्तु गोविन्द all spiritual beings and living here. So therefore, if we prepare the house for them separate, they will be happy. And because we also pray for these gods in Sri Lanka. We have the big places in Sri Lanka, different places, even Kali, even the Chandakumar. We have all the devas. So I wanted to do it long time, but this is the right time now. And I thank you very much also for starting here for this project. And we are together. And we are getting a lot of blessings. And also गच्छन्तु देवता सद्धम्मं मुनिराजस्य सुनन्तो सद्धमक्कदां परित्तसवनकालो अयं वदन्ता परित्तसवनकालो अयं वदन्ता परित्तधम्मसवनकालो अयं वदन्ता नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स
भगवतो अरहतो सम्मा सम्बुद्धस्स इति पिसो भगवारहं सम्मा सम्बुद्धो विद्याचरणसम्पन्नो सुगतो लोकविदु अनुत्तरो पुरिसधम्मधारति दत्तादेव मनुष्याणां बुद्धो भगवति स्वाकातो भगवता धम्मो सन्दिष्टिको अकालिको ऐपस्सिको Buddha Mandir, the Bodhi tree, because they are very, very special blessing, rock blessing. Because Buddha Mandir, we can put the lights and donation also. Here Bodhi tree, if you have the special plan, you can write the Buddha around 28 Buddha lights and everything. You can do the puja, but we got the Buddha and the Bodhi tree and come all the places to the big place. So don't forget. Ready?